प्रियाः श्रोतारः, आकाशवाण्याः सुविशिष्टस्य संस्कृत साप्ताहिकी कार्यक्रमस्य अभिनवे अंकेऽस्मिन् भवतां समेषां हार्दिकं स्वागतम्, अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनम् अंकम् आदाय पुनरेकदा उपस्थितोऽस्मि अहं दिव्यानन्द झा। सहृदयाः श्रोतारः, जानीमः वयं यत् पृथिव्यां विद्यमानेषु अनेकेषु रत्नेषु सुभाषितम् अन्यतमं रत्नं विद्यते। अद्य एतादृशम् एव एकं रत्नम् आदाय उपस्थिता अस्ति मम सहयोगिनी लता। तर्हि श्रूयतां भवद्भिः। धर्मः यो बाधते धर्मो न सधर्मः कुवत्मतत् अविरोधात् तु यो धर्मः सधर्मः सत्यविक्रमः। जो धर्म किसी दूसरे धर्म का विरोधी होता है वह धर्म नहीं, कुमार्ग है। धर्म वही है जिसका किसी दूसरे धर्म से विरोध नहीं होता। मित्राणि, गीता सुगीता कर्तव्या इति व्यासवचनं मनसि निधाय अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र सुमधुरेण स्वरेण लयतालपूर्वकं श्रीमद्भगवद्गीता पाठं करोति अस्माकं सहयोगी नरेन्द्र सेमवालः। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य मरणादतिरिच्यते भयाद्रणादुपरतम् मन्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। अयि जागरूकाः श्रोतारः, इह परिवर्तिनि संसारे प्रतिदिनं नूतनानि आर्थिक राजनीतिक सामाजिकादीनि विविधानि परिवर्तनानि दृग्गोचरी भवन्ति। तद्विषये अस्माभिः नूनं जागरूकैर्भाव्यम्। एतदेव तथ्यं मनसि निधाय प्रस्तूयते साप्ताहिको वैश्विकः वृत्तान्तः साप्ताहिकी वार्ताभागे। अद्य अशेष जगतः साप्ताहिक्यो वार्ताः आदाय उपस्थितो वर्तते अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। असम पश्चिम बंगाल राज्ययोः विधानसभा निर्वाचनेभ्यः प्रथमचाक्रिकं मतदानं सम्पन्नम्। राज्यचतुष्टये विधानसभा निर्वाचनेभ्यः आगामि मंगलवासरे मतदानम् आयोक्ष्यते। प्रसिद्धाय चलच्चित्राभिनेत्रे रजनीकान्ताय नवदशोत्तर द्विसहस्रतमाब्दस्य दादा साहेब फाल्के पुरस्कारः प्रदास्यते। भारते कोविड सूच्यौषधाभियानं सत्वरं विधीयते। इदानीं यावत् 20 लक्षाधिक चतुःकोटिजनैः सूच्यौषधं स्वीकृतम्। सममेव प्रशासनेन कोविड संक्रमणं निराकर्तुं राजकीय प्रशासनेतर केन्द्रेषु च अहोरात्रं सूच्यौषधं प्रदातुं स्वीकृतिः प्रदत्ता। विराट कोहली एकदिवसीय क्रिकेट क्रीडायाः विश्वमानाङ्कने प्रथमस्थाने राराजते। मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते सुकवयः डॉक्टर रामविनय सिंह महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति डॉक्टर सिंह महोदयानां विचारान्। आकाशवाण्याः संस्कृत साप्ताहिक्याम् अद्य विशेष संवादाय वर्तन्ते उपस्थिताः सुकवयः डॉक्टर राम विनय सिंह वर्याः। कविवराः सुनील जोशी अहम् आकाशवाणी पक्षतः भवद्भ्यः स्वागती करोमि विशेष संवाद समुपस्थापनाय कार्यक्रमेऽस्मिन्। कविवराः, सर्वादौ वयं ज्ञातुकामाः यत् कवेः जीवनं कीदृशम्, सः सुरम्य सुबोध्य काव्य प्रकटने कथम् उत्साहान्वितो भवति, कथं च भवतां काव्ययात्रा आरब्धा। मान्याः बन्धवः, भवन्ति कवयोऽपि मानवा एव, अतः कवीनामपि जीवनं तथैव भवति यथा अन्येषां जनानां भवति। किन्तु तत्र किञ्चिन् नावीन्यं भवति कवीनां विषये संवेदनदृष्ट्या। यथा लोके कमपि पुष्पं विलोक्य सामान्याः जनाः
प्रायः औदासीन्यं भजन्ते उत वा मन्दस्मिति ततीभिः मोमुद्यन्ते, किन्तु तत्रैव कोऽपि कविः तमवलोक्य विविध भावभरवचोभिः आनन्दिताः सन्तः विविधेषु शब्दार्थ सम्बन्धेषु निगदन्ति। तेषां वाक्षु काप्यभिनवा एव विच्छत्तिः शरीरिणी नर्तकीव नृत्यन्ती वा भाति। तेषां नवनवोन्मेषशालिनां कवीनां काव्येषु सामाजिकानां जीवनं साधारणीकरण व्यापारेणैव प्रकाशते। समेषां कवीनां जीवने प्रायः रचना प्रक्रिया समाना एव भवति। केषाञ्चित् जीवने सुखानुभूतिरेव प्राबल्यं भजते, केषाञ्चित् तु दुःखानुभूतिरेव, केषाञ्चित् हृदि विप्रलम्भमेव परिरम्भः समाद्रियते, केषाञ्चित् तु तद्व्यतिरिक्तः एव विलोक्यते। ममापि जीवने पीडा परिस्पन्दनेनैव काव्यस्फुरणा जाता। बाल्ये लाल्यमुपेक्ष्य जननी मे स्वर्गं गता, यौवने शिक्षाकालेव पितृचरणाः मां विहाय लोकोत्तरं प्रति प्रस्थिताः। जगन्माता एव मे माता आसीत्, जगत्पिता एव मे पिता चासीत्। तदानीं स्वयमेव चिन्तयन्तु कीदृशी सर्वथानुकूला दशासीत् मे काव्यसर्जनायाः। बाल्यकाले दशमकक्षायामेव मया राष्ट्रवाण्या किञ्चिदलेखि काव्यरूपे, अनन्तरं मोदफलपुरे मुजफ्फरपुरे बिहारप्रान्ते महाकवीनाम् आचार्य जानकीवल्लभशास्त्रिचरणानां कृपाप्रसादादेव काव्यसर्जने विशेषाभिरुचिरजायत। तेषामेव निर्देशने काव्यकलायाः दर्शनं जातम्। तैरेव गुरुवर्यैः मात्राविधानमपि अबोधि। ततः सा सारस्वती धारा साम्प्रतमपि प्रवहति अनारतम्। आचार्याः यदा भवन्तः काशी हिन्दू विश्वविद्यालये अध्यापनरताः आसन् तदा काश्यां ललितकाव्यरचनायाः शास्त्रावगाहन परम्परायाश्च परिवेशः कीदृशः आसीत्? तेन काव्यसृजन परिवेशेन भवन्तः कथं लाभान्विताः जाताः? आम्, यदाहं काशी हिन्दू विश्वविद्यालये अध्ययनरतः आसम् तदानीं नूनमेव काश्यां बहवः मनीषिणः आसन् विविध विद्यापारङ्गताः। तेषां निःशेषशेमुषीकसम्पन्नानां विपश्चिदपश्चिमानां दर्शनेन श्रवणेन च धन्यतामनुभवामि स्म। तदानीं ये विशिष्टाः मनीषिणः आसन् तेषु पूज्याः विद्यापारावारपारिणाः आचार्याः बलदेव उपाध्याय महाभागाः, संस्कृतसंरक्षकाः पूज्याः वासुदेव द्विवेदी महाभागाः, ललित काव्य रचना प्रवीणाः मान्याः शिवजी उपाध्याय महाभागाः प्रमुखाश्चासन्। एतेषां सुरगवी समर्चकानां स्नेहाशीराशयः मत्कृते सर्वदा वर्षन्ति स्म। तदानीं शास्त्रावगाहन परम्परायाः अपि परिवेशः विशिष्टः एव आसीत्। बहवः वैयाकरणाः, साहित्याचार्याः, दार्शनिकाः काश्यां विद्या प्रचारणे दत्तचित्ताः आसन्। नूनमेव या काशी तदानीम् आसीत् कदाचिन्नाधुना द्रष्टुं शक्यते। बन्धवः, कालिदासमुखेन वच्मि ते हिनो दिवसाः गताः। वाक्यमेकं स्मरामि पूज्याचार्य बलदेव उपाध्याय महाभागानां यदा सायन्तनभ्रमणे तैरवोचि, वत्स न केवलं संस्कृतं परीक्षोत्तीर्णाय अध्येतव्यं, त्वया संस्कृत संरक्षणाय संस्कृतम् अध्येतव्यमिति धिया पठ। अद्यापि सा पीयूष पुष्कला वाणी मे कर्णशष्कुली पूरयन्ती प्रतिभाति। नैकाः सन्ति स्मृतयः, किन्तु नताः समयाभावादत्र वाच्याः। कविवराः, भवद्भिः केन्द्रीय शिक्षा मन्त्रिणः एकस्य सुप्रसिद्धस्य हिन्दी खण्डकाव्यस्य प्रतीक्षा इत्यस्य संस्कृतानुवादकार्यम् अपि कृतं वर्तते। तत्काव्यिक समीक्षणे अनुवादकार्ये च यः कोऽपि विशिष्टः अनुभवः जातः तर्हि प्रतिपादयन्तु कृपया। आम्, साम्प्रतं ये सन्ति केन्द्रीय शिक्षा मन्त्रिणः डॉ रमेश पोखरियाल निशंक महाभागाः ते सन्ति मे सुहृदः। इमे महाभागाः हिन्दी भाषायाः लब्ध प्रतिष्ठाः कवयः सन्ति। साहित्यानुराग प्रसङ्गैरेव आवयोः मैत्रित्वं गाढत्वमुपगतम्। एतेषां सुहृद्वराणां निशंक महाभागानां प्रतीक्षा इति नामकं खण्डकाव्यं नूनमेव सर्वथाभिनवं कथानक संबलितं
हिंदी खंडकाव्यं वर्तते। अत्र कवेः सामाजिकी चेतना राष्ट्रभावनाभिः प्रबलिता विलोक्यते। करुणाप्रसङ्गैरपि राष्ट्रभावनायाः परिरक्षणं कथं भवितुं शक्यते इति प्रथयति खण्डकाव्यमिदम्। इदं काव्यं न केवलं मया नोदितं संस्कृतभाषया, प्रत्युत काव्यस्यानुवाद काव्येनैव कृतः। तत्रापि तैरेव छन्दोभिः यैः हिन्दीभाषायां कविभिः व्यरचि। एतादृशं कार्यं कठिनं तु भवत्येव, तथापि वाग्देव्याः कृपाप्रसादात् एतत् सर्वं मया साधितम्। साम्प्रतं काव्यमिदं विदेशेष्वपि बहुषु विश्वविद्यालयेषु पाठ्यक्रमेषु निर्धारितं वर्तते इति विज्ञाय मोमुदीति चेतः। अस्मिन् कोरोना कालेऽपि एतेषां सुहृद् कविवराणाम् एकस्य क्षणिका काव्यस्य अनुवादः याति तमिस्रा इति शीर्षकेण मया विहितः। शीघ्रमेव प्राकाश्यमुपि यास्यतीति इत्याशास्महे। कविवराः अधुना नैके युवजनाः संस्कृतभाषायां सरलकविता, सरसकथा, सुरम्यलेखलेखने प्रवृत्तिमन्तः सन्ति, परञ्च कथम् एतद् आरम्भः करणीयः इति विषये न जानन्ति। तेषां कृते कृपया प्रेरणाप्रदौ वचांसि प्रतिपादयन्तु। मान्याः, साम्प्रतं सन्ति नैके युवानः संस्कृतकाव्यसर्जने निरताः, नैके च प्रयतमानाः काव्यहेतवे। ते समे निवेद्यन्ते प्रथमं संस्कृतभाषायाः प्रवृत्तिबोधनाय। सरलतायाः कठिनतायाः वा नात्र कश्चन प्रश्नः। कवेः वैशिष्ट्यादेव क्वचित् काठिन्यं, क्वचिच्च सारल्यमायाति विषयानुरूपम्। मन्मतेन आत्माभिव्यञ्जनकौशलमेव कवित्वम्। एतत् कौशलं कालक्रमेणैवायाति। प्रत्नेष्वपि नावीन्यानुसन्धानं सर्वथापेक्षितम्। महाकवेः माघस्य प्रसिद्धा उक्तिः वर्तते, क्षणे क्षणे यन्नवतामुपैति तदेव रूपं रमणीयतायाः। रमणीयतायाः प्रतिपादनमेव काव्यस्य भव्यमुद्देश्यम्। अतः युवकवयः प्रार्थ्यन्ते यत्ते प्रथमं प्राक्तन्महाकवीनां काव्यावगाहनं कुर्वन्तु, तदनु काव्यज्ञशिक्षयाभ्यास इति निर्देशनेन अग्रे सरन्तु, श्रेष्ठसर्जनार्थं केवलं, न तु करतालिकालोभलाभाय। शब्दार्थ शरीरस्य उत्तमत्वमेव लोकयात्रायां दीर्घं जीवति, न शब्दार्थ शरीरमात्रम् इत्येव सम्प्रधार्य चेतसि काव्यवर्त्मनि प्रवर्तितव्यम्। कविवराः डॉक्टर रामो विनय सिंह वर्याः भवतां विचारसरण्या निश्चप्रचं युवानः कवयः काव्यसर्जने प्रेरिताः। भवद्भिः स्वीयः समयविशेषः अस्य विशेषसंवादाय प्रकटीकृतः। तदर्थम् अहं भवतां कृते आकाशवाणी पक्षतः प्रदर्शयामि धन्यता वचांसि। नमो नमस्ते। धन्यवादाः। मान्यवराणां सुकवीनां डॉक्टर रामविनय सिंह महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृत समाराधकाः, आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृतस्य संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीय सहयोगिनी सुषमा कुमारी। प्रोफेसर हिमांशु पोटावर्येण केनबरा ऑस्ट्रेलिया देशात् सन्देशः एकः प्रेषितः यत् तत्रत्य विश्वविद्यालये इलेक्ट्रिकल इंजीनियर पदारूढाः कर्मचारिणः वर्षेभ्यः साक्षात् प्रणालिकया साप्ताहिक्याः संस्कृतकक्षाः प्रचाल्यन्ते। तेन डॉक्टर बलदेवानंद सागर वर्याय प्रधानमन्त्रिणः मासिक मन की बात कार्यक्रमस्य सरल संस्कृत अनुवाद कार्याय शुभाशयाः प्रसारिताः। तेन एतदपि स्वीय सन्देशे विलिखितः यत् सरल संस्कृत अनुवाद श्रवणे सर्वदा बहु सुखकरः अथ च आनन्ददायकः च भवति। सागर महोदयेन संस्कृतस्य कृते महान् यत्नः क्रियते। वर्धापनाः बलदेवानंद सागरेभ्यः। अमृतसरस्थ गुरु नानक देव विश्वविद्यालये संस्कृत पाली प्राकृत विभागैः निरन्तरतायां राष्ट्रिय दार्शनिक दिवसः विषयम् अयम् आधृत्य वेबिनार सम्मेलनमेकम् आयोजितम्। अस्य प्रस्तुतकर्ता नवदिल्लीस्थ भारतीय दार्शनिक अनुसंधान परिषदः अवर्तत। महर्षि वाल्मीकि संस्कृत विश्वविद्यालयेन भारतीय स्वतन्त्रतायाः 75 वर्ष सम्पूर्त्यवसरे स्वतन्त्रता अमृत महोत्सवान्तर्गतं विशिष्ट व्याख्यानमेकम् आयोजितम्। अत्र प्रधानमन्त्रिणं नरेन्द्र मोदिनं समेत्य अनेके वरिष्ठाः प्रेरकाः अवर्तन्त। एवमेव
सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, बालमनोवल्लरी प्रभागे अद्य लताविष्टः प्रस्तौति रुचिकरं होलीगीतमेकम्। रमन्तां समीरागरङ्गेण साकं सुचित्ते भवेद् हर्षभावोऽपि नित्यं मिथो भावयद् भव्यरूपेण होल्यं त्रिसंसख्यरङ्गेण लोकारमन्तम् इयं होलिकारङ्गपर्व प्रसिद्धा सुसाख्येन साहं त्वया रञ्जनीय सुचित्तं मदीयं त्वदीयं नितान्तं सदा हार्दभावे प्रपूर्णं भवेत् तत् निवृत्तिर्भवेत् शत्रुतायाश्च लोके प्रवृत्तिर्भवेन्मित्रतायां च लोके महादुःखभारेण मुक्ता जना स्युः इयं होलिका श्रेयसे स्यात् समेभ्यः। अहो सुमधुरं गीतम्। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिन्दी अवधी भाषा संगमम्। प्रथमं वाक्यमस्ति, अस्मिन् वर्षे भारतदेशे स्वतंत्रतायाः अमृत महोत्सवः परिपाल्यते। पहला वाक्य है, भारतवर्ष में इस साल स्वतंत्रता का अमृत महोत्सव मनाया जा रहा है। अवधि में भारतवर्ष में एह साल स्वतंत्रता कय अमृत महोत्सव मनावा जात बाटे। द्वितीयं वाक्यमस्ति, अयं महोत्सवः आगामी वर्षे स्वतंत्रता दिवसं यावत् प्रचलिष्यति। दूसरा वाक्य है, यह महोत्सव अगले वर्ष स्वतंत्रता दिवस तक मनाया जाएगा। अवधि में ई महोत्सव अगले स्वतंत्रता दिवस तक मनावा जाए। तृतीयं वाक्यमस्ति, अमृत महोत्सवाय पंचस्तंभ स्वरूपेण पंच संकल्पाः स्वीकृताः सन्ति। तीसरा वाक्य है, अमृत महोत्सव के लिए 5 स्तंभों के रूप में 5 संकल्प लिए गए हैं। अवधि में अमृत महोत्सव के लिए 5 स्तंभन के रूप में 5 संकल्प लीन गवाबाय। चतुर्थं वाक्यमस्ति, अमृत महोत्सवस्य आरम्भः दाण्डी यात्रायाः दिने अभवत्। चौथा वाक्य है, अमृत महोत्सव का शुभारंभ दाण्डी यात्रा वाले दिन किया गया। अवधि में अमृत महोत्सव का शुभारंभ दाण्डी यात्रा वाले दिन कीन गवा। पंचमं वाक्यमस्ति, प्रधानमन्त्रिणा युवकवयः स्वतंत्रता सेनानीनां गाथा लेखनाय अध्यर्थिताः। पांचवा वाक्य है, प्रधानमंत्री ने स्वतंत्रता सेनानियों की गाथा लिखने के लिए नव युवकों का आह्वान किया। अवधि में प्रधानमंत्री स्वतंत्रता सेनानीन कय गाथा लिखे के वदे नव युवकन कय आह्वान के हेन। धन्यवादाः। मित्राणि, इदानीम् आन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपय घटनानाम् उल्लेखो विधीयते। मार्च मासस्य 30 दिनाङ्के आसीत् सन्तप्रवरस्य तुकारामस्य जयन्ती। मार्च मासस्य 31 दिनाङ्के आसीत् उत्कलस्थापना दिवसः। अस्मिन्नेव दिनाङ्के आसीत् गुरोः श्री अंगददेवस्य जयन्ती। सहृदयाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। कार्यक्रमम् इमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वीयोद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतोऽस्ति संस्कृतसाप्ताहिकी SANSKRITSAAPTAAHIKEE@gmail.com इति। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत्तावत् मङ्गलम्।